कियत् पर्यन्तं कृतम्? किं कृतं? किं कृतम् इति? कृतं छन्दः। छन्दविषये अध्यापकः पद्मावती। नैव छन्दस् मध्ये तत्र कियत् पर्यन्तं कृतम्? अप् टु एवं तत्र केवलं यमाताराजभानसलगम् तदभूत् तदनन्तरं तावदेव वा? एतदुक्तं किल फस्ट् सानुस्वारो विसर्गान्तः तदुक्तं वा? सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्चयः वा पादान्ते त्वसौ वक्रः नेयोन्यो मातृको ऋजुः। एवं किल? अभूत्। अनन्तरं पादादाव्यः वर्णस्य संयोगः क्रमसंज्ञकः। भवती इदानीं पत्रं वर्तते वा तव समीपे? लिखतु, भवान् अपि लिखतु। अहं वदामि। अस्तु। पादादौ करेक्ट इह वर्णस्य संयोगः क्रमसंज्ञकः पुरस्थितेन पुरस्थितेन पुरः स्थितेन पुरस्थितेन तेन स्यात्। लघुता अपि क्वचित् गुरोः Bhaktivedanta Goswami is coming. कहाँ? गोस्वामी। ओके, हरे नमः। सः न जानाति अद्य छन्दः पाठः इति। सः जानाति। जानाति वा? हरे नमः। हरे नमः। हरे नमः। अद्य अस्माभिः छन्दश्शास्त्रं क्रियते। अहं जानामि। जानाति वा? जानामि। एतद् ज्ञातं वा? यमाता राजबाणसलगम् न ज्ञातं। न ज्ञातं। तद् एकवारं लिखतु। पद्मावती वदति। यमाता राजबाणसलगम्। वेरी गुड। कृपया लिखतु एकत्र। इदानीं रष्या देशे शैत्यं वा अधिकं? शैत्यं холодно शैत्यं वर्तते समीचीनं। परन्तु अस्मात् देशे इदानीं किञ्चित् न्यूनता शैत्यस्य न्यूनता अभूत्। कुत्र? यूक्रेन् मध्ये। यूक्रेन् यूक्रेन् तत् केवलम् इदानीं 2 तपांशः वर्तते।
द्वित्रि तथांशः। इदानीं गोस्वामी अम् हाँ करेक्ट यमाता राजभान सलगम ओके हाँ अत्र पश्यतु इदानीं समातराजभानसलगम् हाँ यस् इदानीं रेकॉर्ड करोतु इदानीं छन्दश्शास्त्रे अष्टगणाः सन्ति एकः गणः नाम त्रयाणाम् अक्षराणां मेलनम् यदि अक्षरत्रयं भवति तर्हि एकः गणः भवति एकस्मिन् श्लोके चत्वारः पादाः भवन्ति एकस्मिन् पादे कति अक्षराणि सन्ति इति आलोच्य अस्माभिः तत्र इदं वृत्तं वर्तते इति उच्यते एवञ्च अक्षरछन्दः इति उच्यते अक्षरगणनानन्तरं यदि वृत्तं ब्रूमः तद् अक्षरवृत्तम् अक्षरं छन्दः इति उच्यते मया पूर्वं न उक्तम् अन्यत् वर्तते तत् मात्राच्छन्दः मात्राणां गणनेन यदि वृत्तं ज्ञायते वृत्तं यदि वदामः तर्हि तत् मात्रावृत्तम् इति उच्यते मात्रावृत्तं नाम किम् मात्रावृत्तं नाम दीर्घाक्षरस्य मात्राद्वयं लघु अक्षरस्य एकं मात्रम् इति उच्यते एवञ्च एकस्मिन् पादे मात्राणि कियन्ति वर्तन्ते इति दृष्ट्या यदि वृत्तं ब्रूमः तत् मात्रावृत्तम् इति उच्यते एकस्मिन् पादे कति अक्षराणि सन्ति इति अक्षरगणनानन्तरं यदि वृत्तं ब्रूमः तर्हि तत् अक्षरवृत्तम् इति उच्यते प्रायः अस्माकं संस्कृतसाहित्यविभागे सर्वत्र अक्षरछन्दः अक्षरवृत्तम् एव प्रयुज्यते मात्रावृत्तं न्यूनं भवति कर्नाटकभाषायां कन्नड कर्नाटकभाषायां मात्रावृत्तम् एव अत्यधिकम् अक्षरवृत्तम् अत्यन्तं न्यूनम् ज्ञातं वा इदानीम् अहं वदामि अनुष्टुप् छन्दः इति वर्तते अनुष्टुप् छन्दसि कति अक्षराणि सन्ति एकस्मिन् पादे 8 अक्षराणि सन्ति अनुष्टुप् छन्दसि एवञ्च एकस्मिन् श्लोके कति अक्षराणि भवन्ति आहत्य 32 अक्षराणि भवन्ति 32 letters are there in Anushtup Chandas in the whole shloka. यद्यपि यदि एकस्मिन् श्लोके 32 श्लोकास् भवन्ति 32 वर्णास् भवन्ति लेटर्स् आर् भवन्ति तर्हि एकः ग्रन्थः इति उच्यते ज्ञातं वा एकः ग्रन्थः नाम पद्मावती एकस्मिन् श्लोके 32 लेटर्स् भवेत् अर्थात् एकस्मिन् पादे 8 अक्षराणि भवन्ति अतः इदानीं महाभारतग्रन्थे कति ग्रन्थाः सन्ति इति विचारः 1,00,000
ग्रंथात्मकं महाभारतम् अर्थात यदि 32 लेटर्स भवन्ति तर्हि एकः ग्रन्थः तेन क्रमेण एकलक्षात्मकं ग्रन्थं एकलक्षात्मकग्रन्थः महाभारतग्रन्थे वर्तते इति उच्यते। यदि एवञ्च सर्वे तत्र सर्वे श्लोकाः 32 अक्षरयुक्ताः श्लोकाः इति नियमः नास्ति। क्वचित् एकस्मिन् पादे श्लोके 8 वर्णाः, कुत्रचित् 10, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22 एवं क्रमेण अक्षराणि भवन्ति एकस्मिन् पादे एव। टोटल वर्णानां गणनरीत्या 1,00,000 भवति तावदेव। तथा नियमः। इदानीम् अहं वदामि। इदानीम् एवञ्च धर्मक्षेत्रे कुरुक्षेत्रे इति श्लोकः वर्तते, अथवा वक्रतुंड महाकाय कोटिसूर्यसमप्रभ इति ज्ञातं वा श्लोकः? पद्मावती वदतु शीघ्रम्। आम् इति वदतु, अन्यथा न इति वदतु। No, I don't know this shloka. That's very good. Okay. वक्रतुंड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा इति अत्र भारतदेशे सर्वत्र अयं श्लोकः पठ्यते आरम्भे गणेशस्तोत्रम् इति। अत्यन्तं प्रसिद्धः श्लोकः, सर्वेषां भारतीयानाम् अयं श्लोकः ज्ञातः, सर्वे जानन्ति। तादृश अत्यन्तं परिचितः अयं श्लोकः। भवतु नाम धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय इत्यत्र इत्यस्मिन् श्लोके 4 पादाः भवन्ति। अयं श्लोकः कीदृशः श्लोकः इति चेत् समपादः श्लोकः। एकस्मिन् पादे 8 अक्षराणि, द्वितीयपादे 8 अक्षराणि, तृतीयपादे 8, चतुर्थे 8। क्वचित् एवं न भवन्ति। प्रथमपादे 8 अक्षराणि, द्वितीयपादे 9 अक्षराणि, तृतीयपादे 8 अक्षराणि, चतुर्थपादे 9 अक्षराणि भवन्ति। एवञ्च अयं विषमपादः अयं श्लोकः। ओके, तथापि भवन्ति श्लोकाः, परन्तु अत्यन्तं न्यूनाः। उभयोः वृत्तयोः मेलनं क्वचित् क्रियते। इदानीं शार्दूलविक्रीडितम् इति वर्तते। शार्दूलविक्रीडित छन्दसि किं भवति? एकस्मिन् पादे 19 अक्षराणि भवन्ति शार्दूलविक्रीडित छन्दसि। अनन्तरं मत्तेव विक्रीडितम् इति वर्तते। मत्तेव विक्रीडित श्लोके 20 अक्षराणि भवन्ति। स्रग्धरावृत्ते 21 अक्षराणि भवन्ति। कदाचित् कवयः एवं कुर्वन्ति, प्रथमपादे 19 अक्षराणि शार्दूलविक्रीडितं भवति। अनन्तरं द्वितीयपादे किं कुर्वन्ति? 21 अक्षराणि भवन्ति, स्रग्धरावृत्तं भवति। पुनः तृतीयपादे पुनः शार्दूलविक्रीडितं 19 अक्षराणि भवन्ति। पुनः चतुर्थपादे 21 अक्षराणि भवन्ति। तत् स्रग्धरावृत्तम् इति उच्यते। ज्ञातं वा? एवं क्रमेणापि श्लोकाः विरच्यन्ते, अत्यन्तं न्यूनाः। परं समपादीयश्लोकाः एव सर्वत्र प्रथिताः वर्तन्ते, प्रसिद्धाः वर्तन्ते। इदानीं यथा रामायणमध्ये वर्तते,
रामाय रामभद्राय रामचंद्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। अयं श्लोकः ज्ञातो वा? ज्ञातं वा? समीचीनं। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। अत्र अयं श्लोकः अनुष्टुप् छन्दसि वर्तते। यतः एकस्मिन् पादे 8 अक्षराणि सन्ति। इदानीं हरे राम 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 हरे हरे इति लिखतु। पद्मावती लिखतु एकवारं। त्रिविक्रमः लिखतु। स्पष्टतया तत्र किञ्चित् दूरे दूरे लेखनीयं। हरे राम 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 हरे हरे। अनन्तरम् इदानीं तस्य उपरि किं कर्तव्यं? प्रस्तारः इति उच्यते अस्माभिः। तत् लेखनीयं भवति। नाम हरे राम इत्यत्र ह इति वर्तते लघु लघु अक्षरस्य किं कृते किं क्रियते? 1 लाइन तस्य उपरि लाइन स्ट्रैट लाइन तस्य उपरि अनन्तरं हरे रे इति वर्तते। रे इति दीर्घाक्षरम्। अतः तस्य उपरि किं क्रियते? यस् इति लिख्यते। लिखतु। ज्ञातं वा गोस्वामी? ह्रस्वाक्षरस्य संकेतः स्ट्रैट लाइन, दीर्घाक्षरस्य संकेतः यस् आकारः। एवं क्रमेण क्रियते। कृतामाचार्य। कृतं वा? नैव हरे राम इत्यस्य पूर्णरूपेण दत्तं वा? आम्। सः गोस्वामी प्रति प्रदर्शयतु एकवारम्। प्रदर्शयतु। एवं ब्रह्मणा एतद् लिखितं। ब्रह्मलिपिः इति उच्यते अस्माभिः। लाखो गुरु गुरु लाखो लाखो गुरु गुरु लाखो गुरु लाखो गुरु लाखो लाखो गुरु मंत्र। हरे राम राम
राम हरे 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 नाल्ಕು 5 ಅಯ್ಯವಾ 4 दृश्यते वा दृश्यते हाँ गोस्वामी दृश्यते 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 कथं लिखितं ज्ञातं वा स्पष्टतया हाँ एवं क्रमेण अक्षरत्रयस्य वन लाइन दातव्यम इदानीं न न दृश्यते न दृश्यते वा हो न दृश्यते ए, कैमरा भोः। ए, पद्मावती दृश्यते वा न दृश्यते आचार्य कुतः न दृश्यते कैमरा नास्ति ओ एक मिनिट 1 मिनिट कैमरा बन्धः अस्ति दृश्यते वा इदानीं दृश्यते एवं क्रमेण करणीयम् तत्र उपरि अपि स्थापयितुं शक्यते मया अधः लिखितं तावदेव ज्ञातं वा हा अत्र एवं क्रियते चेत् तत्र किं भवति ह्रस्वाक्षराणि अनन्तरं दीर्घं हा ह्रस्वाक्षरं रे इति दीर्घं रा इति दीर्घं म ह्रस्वं ह ह्रस्वं रे इति दीर्घं ज्ञातं वा गोस्वामी ते जानन्ति के जानन्ति पद्मावती त्रिविक्रमः जानाति अतः भवतां कृते इदानीं पुनः एकवारम् उच्यते तावदेव पद्मावती उत्तरत्र वदतु इदानीं लघु अक्षरं नाम किं ह्रस्वाक्षरं लघु अक्षरं भवति ज्ञातं वा गोस्वामी इति वदतु आम् एवं दीर्घाक्षरं गुरुः भवति तत्र किं किं दीर्घः भवति पद्मावती विसर्ग सहितं नैव तत्र श्लोकः वर्तते किल सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्चयः वापादान्ते त्वसोग्वक्रः ज्ञेयोऽन्यो मातृकोल् अयं श्लोकः लिखितो वा न लिखितं न लिखित इदानीं लिखतु सर्वे लिखन्तु सानुस्वारो यस सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्च यः युक्तपरश्च यः तृतीयपादः वापादान्ते त्वसौ तु प्लस असौ त्वसौ एंड संधि त्वसौ ग्वक्रो ग वक्रो ग वक्रो ग्वक्रो ज्ञेयोऽन्यो
ज्ञेयोन्यो मात्रिको लृजुः लृजुः अंतिम पद पद किम मात्रिको लृजुः ल ऋजुः लृजुः अहं प्रदर्शयामि श्लोकं तत् पश्यन्तु सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्चयः वा पादान्ते स्वसौ ग्वक्रो गुवक्रो ग्वक्रो ज्ञेयोन्यो ज्ञेयोन्यो मात्रिको यस मात्रिको लृजुः करेक्ट पठतु एकवारं स्वानुसार विसर्गन्तो दीर्घयुक्त परश्चयः वापदन्ते वसो वक्रो ज्ञेयोन्यो मात्रिको लृयुः भीमसेनः भीमसेन जोशी गायनं यथा भवति तथा वर्तते अत्यन्तं समीचीनम् अत्र पश्यतु समीचीनं वा मात्रिको ओके एवं लेखनीयम् ओके पद्मावती दृष्टं वा А как сказать чуть-чуть подальше? इदानीं पश्यति दृश्यते वा न अत्र Упари. अत्र न О, замечено. это пари लृजुः ज्ञातं वा इदानीम् एतद् दृष्ट्वा पठतु सा समीचीनं तेन समीचीनतया लिखितं वेरी फैन् तत्र प्रदर्शितं तेन त्रिविक्रमेण समीचीनं सानुस्वा इदानीं वदतु सानुस्वारो विसर्गान्तो सानुस्वारो विसर्गान्तो दीर्घो युक्तपरश्चयः दीर्घो युक्त परश्चयः वापादान्ते त्वसौ ग्वक्रो ज्ञेयोन्यो मात्रिको लृजुः मात्रिको लृजुः समीचीनम् एकवारं वदतु त्रिविक्रमः सानुस्वार विसर्गन्तो दीर्घो युक्त परश्चयः वापदन्ते त्वसौ ग्वक्रो ज्ञेयोन्यो मात्रिको लृजुः फैन् पद्मावती सानुस्वार विसर्गान्तो दीर्घो युक्त परश्चयः वापादान्ते त्वसौ ग्वक्रो ज्ञेयोन्यो मात्रिको लृजुः समीचीनं स्वामीजी गोस्वामी सानुस्वारो विसर्गन्तो दीर्घयुक्त परश्चयः वापदन्ते त्वसो ग्वाक्रो ज्ञेयोन्यो मात्रिको लृयुः समीचीनम् अत्र इदानीम् अस्मिन् श्लोके किमुच्यते दीर्घो नाम कः इति उच्यते अस्मिन् श्लोके दीर्घः कः भवति सानुस्वारः यदि अनुस्वारेण सहितः अक्षरं भवति अनुस्वारेण सहितं भवति अक्षरं तदानीं दीर्घाक्षरम् इति उच्यते ज्ञातं वा
हा उदाहरणं वदतु पद्मावती। यः यः नहीं अनुस्वारः अनुस्वार संस्कृतम् इदं संस्कृतं संस्कृतं समीचीनं। सम् इत्यत्र अनुस्वारः वर्तते अतः सानुस्वारः अनुस्वारेण सहितः अभूत्। यद्यपि अर्धमकारः तत्र लेखनीयः भवतु इदानीम् अन्यत्र सर्वत्रापि तत्र मौनस्वारः इति उक्तं किल अनुस्वारः आगच्छति इति मकारस्य अनुस्वारः आगच्छति इति मध्ये पदे अनुस्वारः आगच्छति अन्तिमे तु तदानीं तत्र अर्धमकारः लिख्यते तावदेव। अनन्तरम् आनन्दः इति लिख्यते अथवा किं लिख्यते संद्रष्टुम् इति लिख्यते क्वचित् सम् इति संयोगः संयोगः इत्यत्र संयोगः इत्यत्र सम् इति वर्तते ततु अनुस्वारेण सहितम् अक्षरम् अतः गुरुः भवति। अनन्तरं विसर्गान्तः विसर्गान्तः अस्मिन् श्लोके वर्तते अन्ते अक्षरः वर्तते किल यः इति वर्तते तत् दीर्घाक्षरः अनन्तरं दीर्घाक्षरं सानुस्वारो विसर्गान्त दीर्घाक्षरः दीर्घाक्षरः कः वर्तते प्रथमाक्षरं सा इति वर्तते सानुस्वारो इत्यत्र सा इति वर्तते तदपि दीर्घाक्षरं भवति सा इति अक्षरम् अनन्तरं युक्तपरश्चयः इत्यस्य अर्थः कः उत्तरत्र यदि संयुक्ताक्षरः भवति तत्पूर्वे स्थितस्य अक्षरस्य गुरुत्वम् एवञ्च इदानीं सानुस्वारो इति वर्तते प्रथमाक्षरं सा इति द्वितीयाक्षरं नु इति वर्तते तृतीयाक्षरं स्वा इति वर्तते एवञ्च स्वा इति अक्षरं किं कीदृशम् अक्षरं स्वा इति अक्षरं युक्ताक्षरम् अथवा संयुक्ताक्षरं संयुक्ताक्षरस्य अक्षरस्य पूर्वे विद्यमानम् अक्षरं किं नु इति अक्षरम् अतः नु इति अक्षरं दीर्घाक्षरं भवति। ज्ञातं वा? ज्ञातम्। अनन्तरं पादान्ते यः वर्तते सः विकल्पः गुरु अक्षरम् अपि भवति लघु अक्षरम् अपि वयं भावयितुं शक्यते। इदानीं पादान्ते कः वर्तते इदानीं सानुस्वारो विसर्गान्तो इति वर्तते तो इति पदं दीर्घाक्षरं भवति यद्यपि तद् दीर्घम् एव वर्तते अतः दीर्घाक्षरं भवति। युक्तपरश्च यः इति वर्तते यः इति अक्षरमपि दीर्घाक्षरं भवति। वापादान्ते त्वसो ग्वक्रो इति वर्तते क्रो इति पदम् अपि दीर्घाक्षरं भवति। ज्ञेयोऽन्यो मातृको ऋजुः इति अन्तिमाक्षरं जुः इति वर्तते तदक्षरमपि गुरुः भवति। अत्र विद्यमानानि चत्वारि वर्णान्यपि गुरु अक्षराणि एव यतः अन्य निमित्तेन गुरु अक्षराणि एव। यदि लघु अक्षरं भवति तर्हि तदपि गुरु अक्षरम् इति स्वीकर्तुं शक्यते। ममकः पन्दवश्चैव। वेरी गुड समीचीनं। कुत्र तत्र किं वदतु किम् अक्षरं तत्र चैव वेरी गुड वेरी ओके चैव वा इति वर्तते यद्यपि वा इति वर्तते वा इति लघु अक्षरं परन्तु पादस्य अन्ते वर्तते अतः वा इति अक्षरं गुरु अक्षरमपि भवितुम् अर्हति लघु अक्षरमपि भवितुम् अर्हति। यदि अस्माकं गुरु अक्षरम् आवश्यकं चेत् तद् गुरु इति परिगणनं कर्तुं शक्यते लघु अक्षरम् आवश्यकं चेत् लघु अक्षरम् इति परिगणितुं शक्यते। ओके इदानीं
तत्र अत्र लेखनीयं पद्मावती सानुस्वारो विसर्गान्तः वर्तते किल अत्र लेखनीयं किं लेखनीयं गुरु अक्षराणि कानि लघु अक्षराणि कानि इति लेखनीयं परन्तु लिखितं वा द्रष्टुं शक्यते वा अत्र पश्यतु अत्र किञ्चित् दूरे भवतु दूरे इदानीं इदानीं समीचीनम् Анусвара с долгой А, оказывается. Два храсва. Ча. Два храсва. विक्रमः एतत् कृतं वा तत्र कंप्यूटर मध्ये प्रायः अभूत् वा गोस्वामी इदानीं किं किं भवति इदानीम् अक्षरत्रयस्य एकः गणः इति भवति проще делать.
एतदपि लिखतु। या माता हाँ, स्पष्टं लिखतु एवमेव। Тут важно долготы запомнить. Да. या माता Ямата. Ра. हाँ, इदानीं रष्यं देशीयानाम् अयमेव क्लेशः। किं दीर्घसन्दर्भे ह्रस्वः उच्यते, ह्रस्वसन्दर्भे दीर्घः उच्यते। एवमेव यदि तथा उच्यते तर्हि ह्रस्वदीर्घानां विषये व्यत्यासः भवति। वृत्तं स्वीकृत्य किमपि कर्तुं न शक्यते भवद्भिः। यतः उच्चारणप्रसङ्गे यदि ह्रस्वदीर्घयोर्व्यत्यासः भवति तर्हि छन्दसि व्यत्यासः भवति। अतः दीर्घाक्षरं चेत् दीर्घमेव वक्तव्यं, ह्रस्वाक्षरं चेत् ह्रस्वमेव वक्तव्यं भवति। इदानीं पश्यतु, यमाता राजभानसलगं दृष्टं वा? एकस्मिन् इदानीं छन्दश्शास्त्रे 8 गणाः सन्ति। पद्मावती वदतु, कति गणाः सन्ति? 8. 8 गणाः सन्ति। प्रथमः गणः कः? या यगणः। यगणः नाम किं? यमाता। य ह्रस्वं माता दीर्घद्वयम्। एवञ्च ह्रस्वानन्तरं यदि दीर्घद्वयं भवति तर्हि यगणः। अनन्तरं मगणो नाम कः? पद्मावती? Мата. Yes, मातारा means दीर्घाक्षरं। यदि दीर्घत्रयं भवति तर्हि मगणः। यमाता। तगणं नाम किम्? ताराला नैव, ताराज। राजा ताराजा मीन्स गुरुः गुरुः लघुः यदि भवति तर्हि तगणः भवति। अनन्तरं भवान् एव वदतु गोस्वामी, ते जानन्ति। राजा भा नैव, जगणं रागान रागान रगण नाम कः? राजभा। राजभा यस, मीन्स गुरु लघु गुरु लघु गुरु। यस, समीचीनम्। अनन्तरं भगवनो नाम जगन राज। जगणो नाम कः? जभान। जभान लघुः गुरुः लघुः मीन्स जगणः भवति। अनन्तरं भागन भगण। भगणो नाम भानस। भानस गुरुः लघुः लघुः लघु भवति चेत् भगणः। अनन्तरं नगन न स ल। यदि 3 अक्षराणि लघु अक्षराणि भवन्ति तर्हि नगणः। नगणः न स ल। अनन्तरं सगणः नाम स ल गम। लघु लघु गुरुः यदि भवति तर्हि सगणः। अनन्तरं किं पद्मावती? ला इत्यस्य किम् अर्थः? लघुः। लघुः। ला इत्यस्य लघुः। गु इत्यस्य गुरुः इत्यर्थः। माता राजबान सा ला गम। ला मीन्स लघुः, गा मीन्स गुरुः। ओके। तत्र अक्षरत्रयं नास्ति, अतः एकः गणः न भवितुम् अर्हति। अक्षरद्वयमेव वर्तते, ला गम इति। गम इत्यत्र अर्धाक्षरं वर्तते, मु इति, अतः परिगणितुं न शक्यते।
अर्धाक्षरस्य परिगणनं न क्रियते। ज्ञातं वा? ज्ञातम् आम् ज्ञातम्। इदानीम् अत्र लिखतु। इदानीं कुत्र लेखनीयम्? इदानीम् एतत् पद्मावती लिखित्वा प्रेषयतु। लिखित्वा मां प्रति प्रदर्शयतु। कुत्र? सानुस्वारो। किं लिखनीयम्? सानुस्वारो। तत्र गणः कः इति लेखनीयम्। ओके। एवं क्रमेण लेखनीयम्। अत्र गणः कः इति लेखनीयम्। पुनः एकवारं दर्शयतु याग याम का प्रदर्शयामि। एतत् पश्यतु। भवान् एव लेखितुं शक्यते। यमाता राजभानसलगम्। नपलगम् सलगम्। सलगम् युक्ता или युक्ता? युक्त परश्चयः। पश्यतु। मा दृष्टं वा त्रिविक्रम? आम् आम् आम्। गोस्वामी? Немножко и подзабылось, да? Ямата. Ягана. Магана. Тагана.
पद्मावती पठतु। पद्मावती आम् पठतु। पठामि। दृश्यते वा? दृश्यते चेत् वदतु। धर्मक्षेत्रे कुरुक्षेत्रे समवेता समवेतायुयुत्सवः। यस यस पुट दी प्रस्तार लघु गुरु सम्यक् दृश्यते वा न दृश्यते वा? दृश्यते। दृश्यते वा? अत्र पुनः पादद्वयं वर्तते। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः इत्यत्र पादद्वयम्। एकः पादः नाम कियत्पर्यन्तं? धर्मक्षेत्रे कुरुक्षेत्रे। ओके फाइन स्टॉप देन समवेता युत्सवः। सो अष्टौ अक्षराणि एकस्मिन् पादे भवन्ति। अतः अयं श्लोकः अनुष्टुप् श्लोकः इत्युच्यते। अनुष्टुप् श्लोकः नाम किम्? अष्टानि पदानि एक अष्टानि अक्षराणि अक्षराणि एकपदौ एकस्मिन् पादे। एकस्मिन् पदे। द्वात्रिंशत् अक्षराणि। यस इदानीं पद्मावती वदतु। धर्मक्षेत्रे कुरुक्षेत्रे इति वर्तते किल? अत्र किं वृत्तं किम्? त्रिविक्रमा अत्र किं वृत्तं किम्? समवृत्तम्। समवृत्तं। यस् समीचीनं। समवृत्तं कस्मिन् छन्दसि वर्तते? अनुष्टुप् छन्दसि। परन्तु अनुष्टुप् छन्दसि बहूनि वर्तन्ते। अनुष्टुप् छन्दसि एव। एवञ्च अत्र धर्मक्षेत्रे कुरुक्षेत्रे इति वर्तते किल? एतत् इदानीं वृत्तस्य नाम किं? छन्दः अनुष्टुप् छन्दः। वृत्तम् अन्यद् अन्यद् भवति। ज्ञातं वा? अतः इदानीं किं वृत्तं? धर्मक्षेत्रे कुरुक्षेत्रे अस्य वृत्तस्य नामधेयं किं? विद्युन्माला। वदतु। विद्युन्माला। नैव भोः रष्या देशीयाः। विद्युन्माला। नैव नैव ह्रस्वदीर्घाणां व्यत्यासः न भवेत्। ओके विद्युन्माला। ओके अतः विद्युन्माला इत्यस्य किं वृत्तं किं? तत्र गणः कथं? मोमो गो गो विद्युन्माला। वदतु। मोमो गो गो विद्युन्माला। फैन्। मोमो गो गो विद्युन्माला माणवकं बत्तलगा। पद्मावती वदतु। हसति। माणवकं बत्तलगाः। I already forget. नैव तथा एवमेव कण्ठस्थीकरणीयं। मन्दं मन्दं वदतु आचार्य। नैव भोः। माणवकं बत्तलगाः। मानवकं बत्तलगाः। हरे नमः। माणवकं बात्तलगाः। मानवकं बत्तलगाः। यस्। मोमो गो गो विद्युन्माला। वदतु। मोमो गो गो विद्युन्माला। मोमो गो गो विद्युन्माला। मोमो गो गो विद्युन्माला। विद्युन्माला इति
अस्य वृत्तस्य नामधेयं ज्ञातं वा? हम्म, हाँ, विद्युन्माला वृत्तं कदा भवति? अनुष्टुप् छन्दसि मो मो गो गो। मो मो इत्यस्य अर्थः कः? मगणः मगणः गुरुः गुरुः यदि भवति तर्हि विद्युन्माला वृत्तं। पद्मावती शीघ्रं वदतु। मगणः मगणः गुरुः गुरुः इति यदि भवति अष्टौ अक्षराणि अभूत् किल इदानीम्? अष्ट अक्षराणि। एवं चेत् विद्युन्माला वृत्तं कुत्र? इदानीम् अत्र पश्यतु, लिखितं मया। मो मो गो गो। विद्युन्माला ज्ञातं वा? अत्रापि किं भवति? मोमो गो गो विद्युन्माला इत्यत्रापि विद्युन्माला वृत्तं भवति। विद्युन्माला। नमधेयस्य अर्थं किं? विद्युन्माला। नैव, विद्युन्माला नाम विद्युत् नाम एतत् किं? करेंट करेंट। Yes. माला मीन्स Garland. गार्लैंड। यस, आकाशप्रदेशे विद्युतां माला भवति, अच्छा। तत् विद्युन्माला। तत् मोमो गो गो विद्युन्माला अत्रापि वर्तते। पश्यतु इदानीं मोमो गो गो विद्युन्माला। तत्र मगणः मगणः गुरुः गुरुः भवति, तर्हि मोमो गो गो विद्युन्माला। अनन्तरम् अन्यद् वर्तते माणवकं बात्तलगाः। तदपि अष्टौ अक्षराणि एव एकस्मिन्। आचार्य, धर्म क्षेत्रे कुरुक्षेत्रे कुरु। Good. Very good. Yes, very good. Because you asked the question. It is not in Vidyunmala Vrittam. Okay. Ekam ekam aksharam vyatyastam vartate. Samichinam va? Vartate va vyatyasaha? धर्मक्षेत्रे कुरुक्षेत्रे कुलगु Куру. Ку. Да. It's Maya Gogo, right? Maya Gogo. Maya Gogo. Kimboho. Momo Gogo Vidyunmala.
Мара. Да. Maya, go, go. Мара. Huh? Ра. Дхармакше Маганаха. Трекуру Раганаха. Раджабха. Гуру Лакху Гуру. Yes. अत्र पश्यतु द्रष्टुं शक्यते वा Mara, go, go. मौनं ध्यानं भूमौ शय्या Mo, मौनं ध्यानं भूमौ शय्या Mono. मौनं ध्यानं Munau Shaya. भूमौ शय्या Bhumau Shaya. यस मौनं ध्यानं भूमौ शय्या कथं वा मौनं ध्यानं भूमौ शय्या Этот किमर्थम? एतत् उदाहरणार्थम् एकः श्लोकः ज्ञातं वा मौनं ध्यानं भूमौ शय्या तथा मौनं ध्यानं भूमौ शय्या गुर्वी तस्य कामावस्था मेघोत्संगे नृत्तासंगा यस्मिन् काले विद्युन्माला Тархи татра лагунасти? Лагунасти? मौनं इदानीम् इदं मो मो गो गो विद्युन्माला इत्यत्र पूर्णरूपेण गुरुः एव वर्तते किल कथम этот भवति नावगच्छामि यतोहि पञ्चमाक्षरं प्रत्येकेषु चरणेषु पञ्चमाक्षरं ह्रस्वं भवेत् तदनन्तरं षष्ठमक्षरं दीर्घं तत् नियमः अनुष्टुप् छन्दसि तथा तथा अन्य अनुष्टुप् छन्दसः नियमः सर्वत्र न भवति अतः प्रायः एवं भवति इति उच्यते इदानीं यतः प्रायः शताधिकाः सन्ति अनुष्टुप् छन्दसि भेदाः अतः इदानीं Падмавати, вы знали это? Да, это же для шлоки правила. А есть не шлоки, есть вот такие вот всякие ануштупхи. Я думал, что шлока всегда, там будет просто различия, в которых там пред ними идут слоги и другие какие-то. А вот этот пятый, шестой, я думал, везде всегда должен быть. Ничего себе. Адбутам ачарья татахам нагьятаван. Ахам Punakhvarам vadatu kripaya aham navagatam. Navagam. मौनं ध्यानं भूमौ शय्या इत्यत्र विद्युन्माला वृत्तम् त्रिविक्रमः किं वदति प्रायः अनुष्टुप् छन्दसि पंचम अक्षरं लघु भवति षष्ठाक्षरं गुरुः भवति इति कश्चन नियमः वर्तते एवञ्च अयं नियमः अत्र वर्तते वा इति तस्य प्रश्नः उत्तरं किं सर्वत्र अनुष्टुप् छन्दसि अयं नियमः इति नास्ति कदाचित् बहुषु अनुष्टुप् छन्दस्सु अयं नियमः वर्तते सर्वत्र अयं नियमः इति नास्ति अतः विद्युन्माला छन्दसि अयं नियमः न अन्वेति तदेव उक्तम् अन्यद् वर्तते अत्रापि न लगति सः नियमः आचार्य इदानीं पश्यतु अत्र
Асмин вишишта вритте саньямаха улангитаха. Ваям вактум шакнумаха. अत्र पश्यतु Ага. माणवकं वत्तलगाः Ага, ага. Манавакам бхатталагаха. एतदपि अनुष्टुप् छन्दसः वृत्तम् ज्ञातं वा В Чандаманджаре есть эти все виды или нет? Или только несколько? Да, конечно. Не, Да? ну, нет, там не все, но там Ну, вот эти, какие-то вот вот эти правила там есть, да. Ух ты, интересно, блин. Надо, видимо, будет засесть. Интересно. Я думал, что это прям железно должно быть в любом ануштубе такое соблюдаться. इदानीं पश्यतु मया अत्र पादः मयैव लिखितः इदानीं किं पठतु Ким? Мама. भक्ति Кинчит адхаха. Адхаха стапаяту. Мауна. Бхакти дня. करेक्ट भक्ति ज्ञाने कृष्णे कार्ये Ага. Бхакти ज्ञाने कृष्णे कार्ये. Видюн мала. Вау. एवं किल Бхакти ज्ञाने कृष्णे कार्ये. Интересно. Этешам вриттанам кутра балоканам бхавитум архати. वृत्तरत्नाकरः Вриттаратнакараха. Тадграндха мама никате насти. Тад анвешанам картавьям. У вас есть такая? Нет, нету, название записала, потом поищу. Поищем. Если я найду, сброшу. Рад. Что мы сейчас делаем? Я устала просто сидеть. Да. Ну, наверное, Ачарья сочиняет пример шлоки. Сходу. Да, интересно. Ну, остальные шлоки в Бхагавад-гите, они следуют, да, большинство из них этому стандартному правилу? Ну, Дхармакшетри, Курукшетри, она тоже как шлока написана. Я вот нашла это правило шлоки шаштам гуруджнеям сарваталагу панчамам двичатухпада йорхрасвам саптамам дирхаманья маньяйох. Да. Именно для шлоки, но ануштуки, они не всегда шлоки. Получается, это класс ануштуб, в котором есть много этих вритта. Очень-очень много разных вритты. Вот как интересно, да. Ну, как бы я понимал, но немножко сейчас яснее становится все.
Так подождите, а почему тогда дхарма, кшетри, ку? Ку короткая же. Короткая. Курукшетри. Так, подождите, что-то не понял. А как там так получилось, а что было 8 всех? Что-то я не понял ничего. Подождите. А почему Ачарья написано было, что все длинные Видюнмала попали? Просто, наверное, вспомнил про него. И потом сказал, хорошо, что спросили. Не понял, что? Я не знаю. Что-то забыл. Сейчас спросим, что-то у меня перегрев произошел. Слышь отсюда. Dharma kshetre kurukshetre vidyunmala va? नैव va? तत्र कश्चन व्यत्यासः वर्तते अत्र कश्चन इदानीं पश्यतु अत्र पश्यतु Ага. Сарвам маргам сайньям спаштам крипая подхаяту. Сарвам न दृश्यते वा Дришяте паранту Я не могу лити читать. акшарам авагаманам кинчит каштам. सर्वं कार्यं सत्यं सत्यं Ага. पद्मावत्या छन्दःशास्त्रं सम्यक् ज्ञातं सर्वं सद्नावत्या सम्यक् ज्ञातं शास्त्रं नित्यं ज्ञातं वा Да. Не зря я написал, что мы как эти... Я там пост написал про то, что сравнение, как вот есть Гарри Поттер, ну, не знаю, фильм, да? Что вас уже зовут работать? Ну, у меня тоже уже скоро урок будет. Так я говорю про то, что вот, ну, если видели Гарри Поттер, да, фильм или книгу, там есть маги и есть обычные. Так вот, я сейчас себя чувствую, как вот это вот, как эти не маги. То есть такие вот именно ачарьи, они как своего рода волшебники. О планах на сегодня? А что спросить? Я тоже не понимаю. Ачарья, Падмавати Таткарья Караная Гантавьям. गच्छतु इदानीं स्टाप् कुर्मः यतः अन्यः पाठः भवति मम इदानीं अस्तु ज्ञातं वा आम् सर्वं पद्मावत्या सर्वं बोध्यं छन्दःशास्त्रं सम्यक् ज्ञातं लिखतु एकत्र लिखतु इदानीं अहं न सम्यक् स्थापितवान् पद्मावत्या सर्वं बोध्यं पद्मावत्या सर्वं बोध्यं छन्दःशास्त्रं सम्यक् ज्ञातम् अत्र किं वृत्तं वर्तते विद्युन्माला मोमो गो विद्युन्माला मोमो गो विद्युन्माला श्लोकं
एवं श्लोकं कथम् अभूत् इदानीं पूर्णं श्लोकं किं भक्तिज्ञानं कृष्णे कार्यम् अथवा भक्तिज्ञाने कृष्णे कार्ये सर्वं कार्यं सत्यं सत्यं पद्मावत्या शास्त्रं बोध्यं छन्दश्शास्त्रं सम्यक् ज्ञातम् एकः श्लोकः कस्मिन् वृत्ते वर्तते विद्युन्माला वृत्ते वर्तते हरे नमः हरे नमः हरे नमः हरे नमः हरे नमः